श्री गायत्री अष्टोत्तरशतनामस्तोत्रम्। तरुणादित्यसङ्काशा सहस्रनयनोज्ज्वला विचित्रमाल्याभरणा तुहिनाचलवासिनी वरदाभयहस्ताब्जा रेवती रणिवासिनी प्रणित्यया विशेषज्ञा यन्त्राकृतविराजिता भद्रपादप्रिया चैव गोविन्दपदगामिनी देवर्षिगणसन्तुष्टा वनमाला विभूषिता स्यन्दनोत्तमसंस्था च धीरजीमूतनिस्वना मत्तमातङ्गगमना हिरण्यकमलासना धीजनाधारनिरता योगिनी योगधारिणी नटनाट्यैकनिरता।